ओम श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हृदिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरान् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य चुरादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 51 पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे वयं तत्र सर्वादौ तत्करोति तदा चष्टे इति गणसूत्रस्थं विचारं कृतवन्तः। तत्र पूर्वस्यैव अयं प्रपञ्चः भवति करोत्याचष्टे इति धात्वर्थमात्रेण निजर्थः इत्युक्तं। लडर्थस्तु अविवक्षितः अन्येषामर्थानां च उपलक्षणीभूतः भवति इत्युक्तम्। उदाहरणं तु पठयति इत्यादि एव अत्र भवति। तदनन्तरं तेनातिक्रामति इति अग्रिमं गणसूत्रम् अस्माभिः पठितम्। अश्वेन अतिक्रामति अश्वयति इति तत्र उदाहरणं दृष्टं। हस्तिना अतिक्रामति हस्तयति इति च उदाहरणं दृष्टं। पश्चात् पुनः गणसूत्रमेकं दृष्टं धातुरूपं च। तस्य अर्थः दृष्टः। णिच् प्रकृतिर्धातुरूपं प्रतिपद्यते नाम प्राप्नोति इति। ततः च शब्दः अनुक्तसमुच्चयार्थः इत्युक्तं। तथा च तत्र कस्य अनुक्तस्य विषयस्य समुच्चयः विवक्षितः वर्तते गणसूत्रकारस्य इति चेत् तद् वार्तिककृता स्फुटीक्रियते। तत्र उक्तम् आख्यानात् कृतस्तदाचष्टे कृल्लुक् प्रकृतिपत्यापत्तिः आख्यानात् कृतस्तदाचष्टे कृल्लुक् प्रकृतिप्रत्यापत्तिः प्रकृतिवच्चकारकम् इति। तत्र कंसवधमाचष्टे कंसं घातयति इत्युदाहरणं। तत्र अपि कंसं हन् इति स्थिते तकारादेशविधायकं सूत्रं पठितम् अस्माभिः। हनस्तो चिण्णलोः इति। हन्तेः तकारः अन्तादेशः स्यात् चिण्णलवर्जे ङितिणिति इत्युक्तम्। पुनश्च तत्र केचन पूर्वपक्षाः तेषां च समाधानमुक्तं। तत्र शङ्का आदौ उपस्थापिता यत् कंसवधमाचष्टे कंसं घातयति इत्यत्र अङ्गसंज्ञा धातुसंज्ञा च कंसविशिष्टस्य प्राप्ता। ततश्च अडद्वित्वयोर्दोषः कंससहितस्य अडागमः द्वित्वं च स्यात् लङि लुङि च लृङि वा अडागमप्रसङ्गः अस्ति एव। अस्तु। किञ्च कुत्वतत्त्वेन स्यातां धातोः स्वरूपग्रहणे तत्प्रत्यये कार्यविज्ञानात् इत्युक्तं। सत्यं नाम अर्धाङ्गीकारेण तस्य परिहारोऽपि उक्तः। प्रकृतिवच्च इति चकारः भिन्नक्रमः कारकञ्च चात्कार्यम्। तत्र नाम अत्र प्रकृतेपि एकप्रकारेण कस्यचित् अनुक्तस्य विषयस्य एव ग्रहणाय किञ्चन कार्यं विवक्षितं वर्तते। तत् किं कार्यम् इति चेत् तत्र उक्तं हेतुमण्णिचः प्रकृतेः हन्यादेः हेतुमण्णौ यादृशं कारकं धातौ अनन्तर्भूतं द्वितीयान्तं यादृशं च कार्यं कुत्वतत्त्वादि तदिहापि इत्यर्थः। तद् प्रकृते नाम अहेतुमण्णिचः प्रसङ्गे प्रकृते अपि भवति इति। प्रकृतगणसूत्रे धात्वर्थं च इत्यादिषु अतः कंसमजीघतत् इत्यादीनि रूपाणि भवन्ति इति। तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। प्रकृतेर्हन्यादेर्हेतुमण्णाविति प्रयुज्यमाने सतीति शेषः कारकमित्यस्य विवरणं द्वितीयान्तमिति। द्वितीया तृतीयादिकारकविभक्त्यन्तमित्यर्थः। हन्ति कंसं कृष्णः तं प्रेरयति इत्यर्थे कंसं घातयति कंसम् अजीघतदित्यादौ हेतुमण्यन्ते प्रयुज्यमाने यद् द्वितीयादिकारकविभक्त्यन्तं यच्च कार्यं कुत्वतत्त्वाडद्वित्वादि तत्सर्वम् आख्यानात् कृतः इत्यस्य उदाहरणे कंसप्रथमाचष्टे कंसं घातयति
कंसपदमाचष्टा कंसमजीघद इत्यादावपि भवतीति फलितं। तत्र कारकमित्यनेन कंसात् षष्ठी निरस्ता उदाहृतहेतुमण्यन्तस्थले कृद्योगाभावेन कर्मणि द्वितीयाया एव सत्त्वात् कार्यमित्यनेन तु कुत्वतत्त्वे कंसस्य अड् द्वित्वनिरासश्चेति बोध्यम्। आख्यानशब्दस्य कथञ्चित् वृत्तानुवादपरः न तु भारतादिप्रसिद्धकंसवधादिकथापरः। तेन राजागमनमाचष्टे राजानम् आगमयति इत्यादि सिद्धं। द्वितीयान्तमित्यत्र द्वितीयाग्रहणम् उपलक्षणं। तेन पुष्ययोगमाचष्टे पुष्येण योजयति इति सिद्ध्यति इति भाष्ये स्पष्टम् इति एतावत्पर्यन्तः व्याख्यायाश्च भागः तत्र अस्माभिः पठितः। अधुना एषः गतपाठः 51 पाठः चुरादिप्रकरणस्य अभूत् प्रवृत्तः। अधुना तावत् चुरादिप्रकरणस्यास्य अस्मत्क्रमे 52 पाठः अग्रे आरब्धो भवति। तत्र अग्रिमं गणसूत्रं पठ्यमानं वर्तते। तदिदञ्च गणसूत्रं कर्तृकरणाद्धात्वर्थे इत्यस्ति। अत्र व्याख्याता कथयति इदमपि गणसूत्रं पदच्छेदं पश्यामः गणसूत्रस्य। तत्र कर्तृकरणात् इति पञ्चम्यन्तं भवति। पञ्चमी विभक्तेः एकवचनान्तं भवति। धात्वर्थे इति च सप्तम्यन्तं भवति। सप्तमी विभक्तेः एकवचनान्तं भवति। समीचीनं। तत्र व्याख्याता कथयति प्रातिपदिकात् धात्वर्थे इत्यस्यैव प्रपञ्चः। एवं खलु। तत्र कथयति तदेव प्रातिपदिकात् धात्वर्थे बहुलमिष्ठवच्च इत्यस्य एव अयं प्रपञ्चः इति भावः। अस्तु, कथयति कर्तुः करणं कर्तृकरणं नाम कर्तृकरणात् इति यत् प्रथमं पदं प्रकृतसूत्रे भवति तस्य विच्छेदं कथयति व्याख्याता। कर्तुः करणं कर्तृकरणं षष्ठीसमासः तत्र। न तु कर्ता च करणं च इति द्वन्द्वः नाम समाहारद्वन्द्वस्तु अत्र न शङ्क्यः। कुतः व्याख्यानात् तदाह कर्तुर्व्यापारार्थमिति मूले सूत्रार्थः द्रष्टव्यः। किमुक्तं कर्तुः व्यापारार्थं यत्करणं चक्षुरादिमात्रं न तु निषेधः उक्तः न तु चक्षुरादिमात्रमित्यर्थः। पद्वाचकात् शब्दात् धात्वर्थे णिच् प्रत्ययः भवति। धात्वर्थश्च कः इति पूर्वमस्माभिः ज्ञातः एव अस्ति खलु। तत्रापि आदिशब्देन इतोपि नाम व्याख्यादिषु आदिशब्दः प्रयुक्तः खलु। इतोपि अन्येपि अर्थः तत्र धात्वर्थत्वेन गृहीतुं शक्याः इति भाति एतावता विवरणेन। अस्तु, प्रायः प्रयोगमनुदिश्येव व्याख्याता कथयति तदाह कर्तुर्व्यापारार्थमिति। कर्तुर्व्यापारार्थं यत् करणं नाम करणग्रहणद्वारा कर्तृग्रहणद्वारा च अयमर्थः आयाति। व्यापारः नाम क्रिया। व्याख्याता कथयति अभिमतफलोत्पादनार्थमित्यर्थः। साधकतमम् इति यावत् इति किं करणम् इति भावः। नन्वेव सति कारणात् इति न करणात् इति कर्तव्यम्। अत्र ककारः न भवेत्। नन्वेव सति करणात् धात्वर्थे इत्येव सिद्धे कर्तृग्रहणं व्यर्थं वा न वा। करणात् धात्वर्थे इत्येव उच्यताम् इत्यतः आह किमाह न तु चक्षुरादिमात्रमिति मूले उक्तं खलु। न तु चक्षुरादिमात्रमित्यर्थः।
कर्तुर्व्यापारार्थं यत् करणं तद्वाचकात् णिच् प्रत्ययः धात्वर्थे, परन्तु चक्षुरादिमात्रं यद्वर्तते तन्न इति कथयति व्याख्याता। कर्तृग्रहणं विहाय करणात् इत्येव उक्तो, नाम सूत्रे करणात् इत्येव उच्येत। कर्तृग्रहणं यदि न क्रियेत चक्षुरादि इन्द्रियमेव सुप्रसिद्धत्वात् करणादिति शब्देन गम्येत इति वा न वा? अतः चक्षुरादीनामेव तत्र ग्रहणं स्यात् इति, तेषामपि करणत्वम् अस्ति, एवं खलु। दर्शनक्रियायां चक्षुः अपि करणं भवितुम् अर्हति खलु, परन्तु तथा न। प्रकृते तु कर्तुः व्यापारार्थं यत् करणं, कर्त्रा स्वयं यः व्यापारः कर्तव्यः भवति तदर्थं यत् करणं तत्करणवाचकात् तत्र णिच् प्रत्ययः भवति धात्वर्थे। अत्र व्याख्याता इतोपि कथयन्नस्ति, विवरणं कथयति। वस्तुतस्तु साधकतमं करणमिति करणस्य ग्रहणौचित्यात् कर्तृग्रहणं स्पष्टार्थमेव, नाम अत्र शास्त्रसिद्धस्य एव ग्रहणं भविष्यति यदि करणग्रहणमेव क्रियते तर्हि तथापि कर्तृग्रहणमत्र स्पष्टार्थमेव। कथयति केचित्तु कर्तृकरणात् द्वन्द्वमाश्रित्य देवदत्तेन वाचयति देवदत्तयतीति कर्तुरुदाजहरुः, नाम केचन तु अत्र एवं रीत्या उदाहरणं यच्छन्ति। कर्तृकरणात् इति द्वन्द्वमेव आश्रित्य कर्तुः यत् करणं तस्मात् देवदत्तेन वाचयति देवदत्तयति इति, नाम कश्चन तत्र प्रयोजककर्ता वर्तते यज्ञदत्तः, तत् प्रयोजककर्तृकरणत्वं भजते देवदत्तः, तेन वाचयति। अतः तादृशमर्थम् आदाय ते देवदत्तयति कर्तुः इति उदाजहरुः, एवं रीत्या उदाहरणं केचन अत्र प्रस्तुवन्ति इति तत्र उच्यते। एवं खलु इति अत्र कश्चन विशेषः अर्थपरतया उक्तः। उदाहरणं पश्यामः। असिना हन्ति असयति इत्यस्ति। तत्र असिः करणम् अस्ति, कर्तुः व्यापारार्थं हननरूपस्य व्यापारार्थं प्रयुज्यमानं करणं वर्तते। असिः नाम खड्गविशेषः। तेन हन्ति, हन्ति इति अत्र धात्वर्थः स्वीकृतः वर्तते, अतः हननं करोति इति। अतः अस्मिन् अर्थे अत्र असि इति शब्दात् णिच् प्रत्ययः भवति, एवं खलु। ततः असि इत्यत्र विद्यमानस्य इकारस्य लोपः भवति टेः इत्यनेन, यतोहि इष्टपदभावः अस्ति अत्र, एवं खलु। अतः ण्यन्तः पुनरपि अत्र तत्र असि इति धातुः सिद्धः भवति, एवं खलु इत्यस्ति विशेषः। ततः असि इति लटिपरस्मैपदपक्षे असयति असयतः असयन्ति असयसि असयथः असयथ असयामि असयावः असयामः, आत्मनेपदपक्षे असयते असयेते असयन्ते असयसे असयेथे असयध्वे असये असयावहे असयामहे। ततः लीटिपरस्मैपदपक्षे असयांचकार असयांचक्रतुः असयांचक्रुः असयांचकर्थ असयांचक्रतुः असयांचक्रुः, नैव असयांचक्र असयांचकार असयांचकर असयांचक्रुव असयांचक्रुम। तथा भूलिटि असयां बभूव असयां बभूवतुः असयां बभूवुः असयां बभूविथ असयां बभूवथुः असयां बभूव असयां बभूव असयां बभूविव असयां बभूविम। ततः असिलिटि असयामास असयामासतुः असयामासुः असयामासिथ असयामासथुः असयामास असयामास असयामासिव असयामासिम। ततः लुटि परस्मैपदपक्षे
असयिता असयितारौ असयितारः असयितासि असयितास्थः असयितास्थः अनैव लिटि आत्मनेपदपक्षेन उक्तानि खलु मया असयाञ्चक्रे असयाञ्चक्राते असयाञ्चक्रिरे असयाञ्चकृषे असयाञ्चक्राथे असयाञ्चक्रिड्वे असयाञ्चक्रे असयाञ्चक्रुवहे असयाञ्चक्रिमहे। ततः लुटि परस्मैपदपक्षे असयिता असयितारौ असयितारः असयितासि असयितास्थः असयितास्थः असयितास्मि असयितास्वः असयितास्मः। आत्मनेपदपक्षे असयिता असयितारौ असयितारः असयितासे असयितासाथे असयिताध्वे असयिताहे असयितास्वहे असयितास्महे। ततः लृटि परस्मैपदपक्षे अशिष्यति अशिष्यतः अशिष्यन्ति अशिष्यसि अशिष्यथः अशिष्यथ अशिष्यामि अशिष्यावः अशिष्यामः। आत्मनेपदपक्षे अशिष्यते अशिष्येते अशिष्यन्ते अशिष्यसे अशिष्येथे अशिष्यध्वे अशिष्ये अशिष्यावहे अशिष्यामहे। लोटि परस्मैपदपक्षे असयतु असयतात् असयताम् असयन्तु असय असयतात् असयतम् असयत असयानि असयाव असयाम। आत्मनेपदपक्षे असयताम् असयेताम् असयन्ताम् असयस्व असयेथाम् असयध्वम् असयै असयावहै असयामहै। ततः लङि आटि वृद्धौ च आसयत् आसयताम् आसयन् आसयः आसयतम् आसयत आसयम् आसयाव आसयाम इति परस्मैपदपक्षे आसयत आसयेताम् आसयन्त आसयथाः आसयेथाम् आसयध्वम् आसये आसयावहि आसयामहि। विधिलिङ्गि परस्मैपदपक्षे असयेत् असयेताम् असयेयुः असयेः असयेतम् असयेत असयेयम् असयेव असयेम। आत्मनेपदपक्षे असयेत असयेयाताम् असयेरन् असयेथाः असयेयाथाम् असयेध्वम् असयेय असयेवहि असयेमहि। ततः आशीलिङ्गि परस्मैपदपक्षे अस्यात् अस्यास्ताम् अस्यासुः अस्याः अस्यास्तम् अस्यास्ता अस्यासम् अस्यास्व अस्यास्म। आत्मनेपदपक्षे असयिषीष्ट असयिषीयास्ताम् असयिषीरन् असयिषीष्ठाः असयिषीयास्थाम् असयिषीढ्वम् असयिषीय असयिषीवहि असयिषीमहि। ततः लुङि परस्मैपदपक्षे आसिसत् आसिसताम् आसिसन् आसिसः आसिसतम् आसिसत आसिसम् आसिसाव आसिसाम्। ततः आत्मनेपदपक्षे आसिसता आसिसेताम् आसिसन्त आसिसथाः आसिसेथाम् आसिसध्वम् आसिसे आसिसावहि आसिसामहि। लृङि परस्मैपदपक्षे असयिष्यत् असयिष्यताम् असयिष्यन् नैव नैव आडागमः खलु। अतः आसयिष्यत् आसयिष्यताम् आसयिष्यन् आसयिष्यः आसयिष्यतम् आसयिष्यत आसयिष्यम् आसयिष्याव आसयिष्याम। एवं खलु। ततः आत्मनेपदपक्षे आसयिष्यत आसयिष्येताम् आसयिष्यन्त आसयिष्यथाः आसयिष्येथाम् आसयिष्यध्वम् आसयिष्ये आसयिष्यावहि आसयिष्यामहि इति एतद्धातुगतः विशेषः एतद्गणसूत्रगतः विशेषः च अत्र भवति। अग्रे मूले अग्रे धातुः वर्तते वल्क इति। वल्कदर्शने इत्येतस्य रूपाणि अधुना कथयामः। तत्र अणिचि अलोपे च सति वल्कि इति धातुः अत्र सिद्धः भवति। अत्र लटि परस्मैपदपक्षे वल्कयति वल्कयतः वल्कयन्ति वल्कयसि वल्कयथः वल्कयथ वल्कयामि वल्कयावः वल्कयामः। आत्मनेपदपक्षे वल्कयते वल्कयेते वल्कयन्ते वल्कयसे वल्कयेथे वल्कयध्वे वल्कये वल्कयावहे वल्कयामहे। ततः लिटि परस्मैपदपक्षे
वल्कयाञ्चकार वल्कयाञ्चक्रतुः वल्कयाञ्चक्रुः वल्कयाञ्चकर्थ वल्कयाञ्चकृतुः वल्कयाञ्चक्र वल्कयाञ्चकार वल्कयाञ्चकर वल्कयाञ्चकृभ वल्कयाञ्चकृम भुविलिटि वल्कयां बभूव वल्कयां बभूवतुः वल्कयां बभूवुः वल्कयां बभूविध वल्कयां बभूवतुः वल्कयां बभूव वल्कयां बभूव वल्कयां बभूविव वल्कयां बभूविम असिलिटि वल्कयामास वल्कयामासतुः वल्कयामासुः वल्कयामासिथ वल्कयामासतुः वल्कयामास वल्कयामास वल्कयामासिव वल्कयामासिम। ततः आत्मनेपदपक्षे वल्कयाञ्चक्रे वल्कयाञ्चक्राते वल्कयाञ्चक्रिरे वल्कयाञ्चक्रिषे वल्कयाञ्चक्राते वल्कयाञ्चक्रिड्भे वल्कयाञ्चक्रे वल्कयाञ्चक्रिवहे वल्कयाञ्चक्रिमहे लुटि वल्कयिता वल्कयितारौ वल्कयितारः वल्कयितासि वल्कयितास्थः वल्कयितास्थ वल्कयितास्मि वल्कयितास्वः वल्कयितास्मः। आत्मनेपदपक्षे वल्कयिता वल्कयितारौ वल्कयितारः वल्कयितासे वल्कयितासाथे वल्कयिताद्वे वल्कयिताहे वल्कयितास्वहे वल्कयितास्महे। ततः लुटि परस्मैपदपक्षे वल्कयिष्यति वल्कयिष्यतः वल्कयिष्यन्ति वल्कयिष्यसि वल्कयिष्यथः वल्कयिष्यथ वल्कयिष्यामि वल्कयिष्यावः वल्कयिष्यामः। आत्मनेपदपक्षे वल्कयिष्यते वल्कयिष्येते वल्कयिष्यन्ते वल्कयिष्यसे वल्कयिष्येथे वल्कयिष्यद्वे वल्कयिष्ये वल्कयिष्यावहे वल्कयिष्यामहे। लोटि परस्मैपदपक्षे वल्कयतु वल्कयतात् वल्कयतां वल्कयन्तु वल्कय वल्कयतात् वल्कयतं वल्कयत वल्कयानि वल्कयाव वल्कयाम। आत्मनेपदपक्षे वल्कयतां वल्कयेतां वल्कयन्तां वल्कयस्व वल्कयेथां वल्कयध्वं वल्कयै वल्कयावहि वल्कयामहि। तथा लङि परस्मैपदपक्षे अवल्कयत् अवल्कयताम् अवल्कयन् अवल्कयः अवल्कयतम् अवल्कयत अवल्कयम् अवल्कयाव अवल्कयाम। आत्मनेपदपक्षे अवल्कयत अवल्कयेताम् अवल्कयन्त अवल्कयथाः अवल्कयेथाम् अवल्कयध्वम् अवल्कये अवल्कयावहि अवल्कयामहि। विधिलिङि परस्मैपदपक्षे वल्कयेत् वल्कयेतां वल्कयेयुः वल्कयेः वल्कयेतं वल्कयेत वल्कयेयं वल्कयेव वल्कयेम। आत्मनेपदपक्षे वल्कयेत वल्कयेयातां वल्कयेरन् वल्कयेथाः वल्कयेयाथां वल्कयेध्वं वल्कयेय वल्कयेवहि वल्कयेमहि। ततः आशीलिङि परस्मैपदपक्षे वल्क्यात् वल्क्यास्तां वल्क्यासुः वल्क्याः वल्क्यास्तं वल्क्यास्त वल्क्यासं वल्क्यास्व वल्क्यास्म। आत्मनेपदपक्षे वल्कयिषीष्ट वल्कयिषीयास्तां वल्कयिषीरन् वल्कयिषीष्ठाः वल्कयिषीयास्थां वल्कयिषीढ्वं वल्कयिषीय वल्कयिषीवहि वल्कयिषीमहि। ततः लुङि परस्मैपदपक्षे अववल्कत् अववल्कताम् अववल्कन् अववल्कः अववल्कतम् अववल्कता अववल्कम् अववल्काव अववल्काम। आत्मनेपदपक्षे अववल्कता अववल्केताम् अववल्कन्त अववल्कथाः अववल्केथाम् अववल्कध्वम् अववल्के अववल्कावहि अववल्कामहि। लृङि परस्मैपदपक्षे अवल्कयिष्यत् अवल्कयिष्यताम् अवल्कयिष्यन् अवल्कयिष्यः अवल्कयिष्यतम् अवल्कयिष्यत अवल्कयिष्यम् अवल्कयिष्याव अवल्कयिष्याम। आत्मनेपदपक्षे अवल्कयिष्यत अवल्कयिष्येताम् अवल्कयिष्यन्त अवल्कयिष्यथाः अवल्कयिष्येथाम् अवल्कयिष्यध्वम् अवल्कयिष्ये अवल्कयिष्यावहि अवल्कयिष्यामहि। यानि प्रकृते अदन्तकरणस्य प्रयोजनं तावत् नाम लघुपदगुणप्राप्तिः वा अथवा लुङादिषु अस्य प्रयोजनं नास्ति। अतः अदन्तकरणमस्य णिचः पाक्षिकत्वे लिङ्गं भवति। अतः णिजभावपक्षे लटि वल्कति वल्कतः वल्कन्ति वल्कसि वल्कथः वल्कथः वल्कामि वल्कावः वल्कामः लिटि क्री क्री लिटि वल्काञ्चकार वल्काञ्चक्रतुः वल्काञ्चक्रुः वल्काञ्चकर्थ वल्काञ्चक्रतुः वल्काञ्चक्र वल्काञ्चकार वल्काञ्चकर वल्काञ्चकृ वल्काञ्चकृम भुविलिटि वल्कां बभूव वल्कां बभूवतुः वल्कां बभूवुः वल्कां बभूविथ वल्कां बभूवथुः वल्कां बभूव वल्कां बभूव वल्कां बभूविव वल्कां बभूविम असिलिटि वल्कामास वल्कामासतुः वल्कामासुः वल्कामासिथ वल्कामासथुः वल्कामास वल्कामास वल्कामासिव वल्कामासिम लुटि वल्किता वल्कितारौ वल्कितारः वल्कितासि वल्कितास्थः वल्कितास्थ वल्कितास्मि वल्कितास्वः वल्कितास्मः लृटि
वल्किष्यति वल्किष्यतः वल्किष्यन्ति वल्किष्यसि वल्किष्यत्थः वल्किष्यथः वल्किष्यामि वल्किष्यावः वल्किष्यामः लोटि वल्कतु वल्कतात् वल्कतां वल्कन्तु वल्कवल्कतात् वल्कतं वल्कत वल्कानि वल्काव वल्काम लङि अवल्कत् अवल्कताम् अवल्कन् अवल्कः अवल्कता अवल्कः अवल्कतम् अवल्कता अवल्कम् अवल्काव अवल्काम विध्नि वल्केत् वल्केतां वल्केयुः वल्केः वल्केतं वल्केत वल्केयं वल्केव वल्केम आशिलिङि वल्क्यात् वल्क्यास्तां वल्क्यासुः वल्क्याः वल्क्यास्तं वल्क्यास्त वल्क्यासं वल्क्यास्व वल्क्यास्म लुङि अवल्कीत् अवल्किष्टाम् अवल्किषुः अवल्कीः अवल्किष्टम् अवल्किष्ट अवल्किषम् अवल्किष्व अवल्किष्म लृङि अवल्किष्यत् अवल्किष्यताम् अवल्किष्यन् अवल्किष्यः अवल्किष्यतम् अवल्किष्यत अवल्किष्यम् अवल्किष्याव अवल्किष्याम इति इमानि रूपाणि भवन्ति। अग्रे धातुः वर्तते चित्रीकरणे चित्रीकरणे अयं धातुः वर्तते आलेख्यकरणे इत्यर्थः नाम चित्रनिर्माणार्थे अयं धातुः भवति। कदाचित् दर्शने व्याख्याता कथयति कदाचित् दर्शने इति कथयति चित्रेत्यनुवर्तते इति तदा चित्र इत्ययमिति नाम कदाचित् दर्शनार्थे अपि दृश्यते अयं धातुः कथयति चित्र इत्ययम् अद्भुतदर्शने णिचन् लभते इति कथयति कदाचित् दर्शने इत्यस्य विवरणम् अदभुतदर्शने इति कदाचित् दर्शने इत्यस्य विवरणम् अस्ति मूले इदं किं कदाचित् अद्भुतदर्शने इति कथयति चित्रीकरण कदाचित् दर्शनयोरित्येव सुवचं नाम एवमेव अर्थनिर्देशः कर्तुं शक्यते स्म स्पष्टताधिक्यमपि भवति स्म इति भावः। अस्तु मूले चित्रयति इति एकं रूपं दत्तमस्ति अत्र अपि नाम अदन्तकरणं णिचः पाक्षिकत्वेव लिङ्गं भवति यतोहि णिचि परतः तस्य विशिष्य प्रयोजनं किमपि नास्ति। अस्तु तत्र णिचि अलोपे च सति चित्रि इति धातुः भवति अस्य लटिपरस्मैपदपक्षे चित्रयति चित्रयतः चित्रयन्ति चित्रयसि चित्रयत्थः चित्रयथ चित्रयामि चित्रयावः चित्रयामः आत्मनेपदपक्षे चित्रयते चित्रयेते चित्रयन्ते चित्रयसे चित्रयेथे चित्रयद्धे चित्रये चित्रयावहे चित्रयामहे लिटिपरस्मैपदपक्षे चित्रयाञ्चकार चित्रयाञ्चक्रतुः चित्रयाञ्चक्रुः चित्रयाञ्चकर्थ चित्रयाञ्चक्रतुः चित्रयाञ्चक्र चित्रयाञ्चकार चित्रयाञ्चकर चित्रयाञ्चकृव चित्रयाञ्चकृम भुविलिटि चित्रयां बभूव चित्रयां बभूवतुः चित्रयां बभूवुः चित्रयां बभूविथ चित्रयां बभूवतुः चित्रयां बभूव चित्रयां बभूव चित्रयां बभूविव चित्रयां बभूविम असिलिटि चित्रयामास चित्रयामासतुः चित्रयामासुः चित्रयामासिथ चित्रयामासथुः चित्रयामास चित्रयामास चित्रयामासिव चित्रयामासिम लिटि आत्मनेपदे चित्रयाञ्चक्रे चित्रयाञ्चक्राते चित्रयाञ्चक्रिरे चित्रयाञ्चकृषे चित्रयाञ्चक्राथे चित्रयाञ्चकृड्वे चित्रयाञ्चक्रे चित्रयाञ्चकृवहे चित्रयाञ्चकृमहे ततः लूटि परस्मैपदपक्षे चित्रयिता चित्रयितारौ चित्रयितारः चित्रयितासि चित्रयितास्थः चित्रयितास्थः चित्रयितास्मि चित्रयितास्वः चित्रयितास्मः आत्मनेपदपक्षे चित्रयिता चित्रयितारौ चित्रयितारः चित्रयितासे चित्रयितासाथे चित्रयिताद्भे चित्रयिताहे चित्रयितास्वहे चित्रयितास्महे लृटि परस्मैपदपक्षे चित्रयिष्यति चित्रयिष्यतः चित्रयिष्यन्ति चित्रयिष्यसि चित्रयिष्यथः चित्रयिष्यथ चित्रयिष्यामि चित्रयिष्यावः चित्रयिष्यामः आत्मनेपदपक्षे चित्रयिष्यते चित्रयिष्येते चित्रयिष्यन्ते चित्रयिष्यसे चित्रयिष्येथे चित्रयिष्यद्भे चित्रयिष्ये चित्रयिष्यावहे चित्रयिष्यामहे ततः लोटि परस्मैपदपक्षे चित्रयतु चित्रयतात् चित्रयतं चित्रयत चित्रय नैव चित्रयतु चित्रयतात् चित्रयतां चित्रयन्तु चित्रयतात् चित्रयतं चित्रयत चित्रयाणि चित्रयाव चित्रयाम आत्मनेपदपक्षे चित्रयतां चित्रयेतां चित्रयन्तां चित्रयस्व चित्रयेथां चित्रयध्वं चित्रयै चित्रयावहि चित्रयामहि लङि परस्मैपदपक्षे अचित्रयत् अचित्रयताम् अचित्रयन् अचित्रयः अचित्रयतम् अचित्रयत अचित्रयम् अचित्रयाव अचित्रयाम आत्मनेपदपक्षे अचित्रयत अचित्रयेताम् अचित्रयन्त अचित्रयथाः अचित्रयेथाम् अचित्रयध्वम् अचित्रये अचित्रयावहि अचित्रयामहि
विधिः परस्मैपदपक्षे चित्रयेत् चित्रयेतां चित्रयेयुः चित्रयेः चित्रयेतं चित्रयेत चित्रयेयं चित्रयेव चित्रयेम आत्मनेपदपक्षे चित्रयेता चित्रयेयातां चित्रयेरन् चित्रयेथाः चित्रयेयाथां चित्रयेद्धं चित्रयेया चित्रयेवहि चित्रयेमहि आश्विनी परस्मैपदपक्षे चित्रयात् चित्रयास्तां चित्रयासुः चित्रयाः चित्रयास्तं चित्रयास्ता चित्रयासं चित्रयास्व चित्रयास्म आत्मनेपदपक्षे चित्रयीषीष्ठ चित्रयीषीयास्तां चित्रयीषीरन् चित्रयीषीष्ठाः चित्रयीषीयास्थां चित्रयीषीढ्वं चित्रयीषीय चित्रयीषीवहि चित्रयीषीमहि लुङि परस्मैपदपक्षे अचिचित्रत् अचिचित्रताम् अचिचित्रन् अचिचित्रः अचिचित्रतम् अचिचित्रत अचिचित्रम् अचिचित्राव अचिचित्राम आत्मनेपदपक्षे अचिचित्रत अचिचित्रेताम् अचिचित्रन्त अचिचित्रथाः अचिचित्रेथाम् अचिचित्रध्वम् अचिचित्रे अचिचित्रावहि अचिचित्रामहि लृङि परस्मैपदपक्षे अचित्रयिष्यत् अचित्रयिष्यताम् अचित्रयिष्यन् अचित्रयिष्यः अचित्रयिष्यतम् अचित्रयिष्यत अचित्रयिष्यम् अचित्रयिष्याव अचित्रयिष्याम आत्मनेपदपक्षे अचित्रयिष्यत अचित्रयिष्येताम् अचित्रयिष्यन्त अचित्रयिष्यथाः अचित्रयिष्येथाम् अचित्रयिष्यध्वम् अचित्रयिष्ये अचित्रयिष्यावहि अचित्रयिष्यामहि इति रूपाणि भवन्ति। ततः निजभावपक्षे लटि परस्मै लटि चित्रति चित्रतः चित्रन्ति चित्रसि चित्रथः चित्रथा चित्रामि चित्रावः चित्रामः अदन्तः अयम् अनेकाच् अतः आमन्तात् कृभ्वस्ति नाम अनुप्रयोगः भविष्यति। तत्र क्रीलिटि चित्राञ्चकार चित्राञ्चक्रतुः चित्राञ्चक्रुः चित्राञ्चकर्थ चित्राञ्चक्रतुः चित्राञ्चक्र चित्राञ्चकार चित्राञ्चकर चित्राञ्चक्रुव चित्राञ्चकृम भुविलिटि चित्राम्बभूव चित्राम्बभूवतुः चित्राम्बभूवुः चित्राम्बभूविथ चित्राम्बभूवथुः चित्राम्बभूव चित्राम्बभूव क्षन्तव्यं मध्यमपुरुषं पुनः वदामि चित्राम्बभूविथ चित्राम्बभूवथुः चित्राम्बभूव चित्राम्बभूव चित्राम्बभूविव चित्राम्बभूविम असिलिटि चित्रामासा चित्रामासतुः चित्रामासुः चित्रामासिथ चित्रामासथुः चित्रामासा चित्रामासा चित्रामासिव चित्रामासिम लुटि चित्रिता चित्रितारौ चित्रितारः चित्रितासि चित्रितास्थः चित्रितास्थ चित्रितास्मि चित्रितास्वः चित्रितास्मः लृटि चित्रिष्यति चित्रिष्यतः चित्रिष्यन्ति चित्रिष्यसि चित्रिष्यथः चित्रिष्यथः चित्रिष्यामि चित्रिष्यावः चित्रिष्यामः लोटि चित्रतु चित्रतात् चित्रतां चित्रन्तु चित्रचित्रतात् चित्रतं चित्रत चित्राणि चित्राव चित्राम लङि अचित्रत् अचित्रताम् अचित्रन् अचित्रः अचित्रतम् अचित्रत अचित्रम् अचित्राव अचित्राम विधिः चित्रेत् चित्रेतां चित्रेयुः चित्रेः चित्रेतं चित्रेत चित्रेयं चित्रेव चित्रेम आशिनी चित्रयात् चित्रयास्तां चित्रयासुः चित्रयाः चित्रयास्तं चित्रयास्ता चित्रयासं चित्रयास्व चित्रयास्म लुङि अचित्रीत् अचित्रिष्टाम् अचित्रिषुः अचित्रीः अचित्रिष्टम् अचित्रिष्टा अचित्रिषम् अचित्रिष्व अचित्रिष्म लृङि अचित्रिष्यत् अचित्रिष्यताम् अचित्रिष्यन् अचित्रिष्यः अचित्रिष्यतम् अचित्रिष्यत अचित्रिष्यम् अचित्रिष्याव अचित्रिष्याम इति इमानि रूपाणि भवन्ति। ततः अग्रे धातुः वर्तते अंससमाघाते समाघातार्थकः अयं धातुः वर्तते। समाघातः नाम तदेव आघातदानम् अस्य लटि परस्मैपदपक्षे नैव णिचि अलोपे अंसि इति धातुः सिद्धः भवति। अत्रापि अदन्तकरणस्य विशेषे प्रयोजनम् अणौ परतः नास्ति, अतः अदन्तकरणं णिचः पाक्षिकत्वे लिङ्गं भवति इति अत्र ज्ञेयम्। लटि परस्मैपदपक्षे अंसयति अंसयतः अंसयन्ति अंसयसि अंसयत्थः अंसयथः अंसयामि अंसयावः अंसयामः आत्मनेपदपक्षे अंसयते अंसयेते अंसयन्ते अंसयसे अंसयेथे अंसयध्वे अंसये अंसयावहे अंसयामहे। लिटि परस्मैपदपक्षे अंसयाञ्चकार अंसयाञ्चक्रतुः अंसयाञ्चक्रुः अंसयाञ्चकर्थ अंसयाञ्चक्रतुः अंसयाञ्चक्रः अंसयाञ्चकार अंसयाञ्चकृव अंसयाञ्चकृ अंसयाञ्चकृव अंसयाञ्चकृम। ततः अग्रे भुवि लिटि अंसयां बभूव अंसयां बभूवतुः अंसयां बभूवुः अंसयां बभूविथ अंसयां बभूवथुः अंसयां बभूव अंसयां बभूव अंसयां बभूविव अंसयां बभूविम। असि लिटि
अंसयामास अंसयामासतुः अंसयामासुः अंसयामासिथ अंसयामासथुः अंसयामास अंसयामास अंसयामासिव अंसयामासिम। ततः आत्मनेपदपक्षे अंसयाञ्चक्रे अंसयाञ्चक्राते अंसयाञ्चक्रिरे अंसयाञ्चक्रुषे अंसयाञ्चक्राथे अंसयाञ्चक्रिड्भे अंसयाञ्चक्रे अंसयाञ्चक्रिवहे अंसयाञ्चक्रिमहे। लुटि परस्मैपदपक्षे अंसयिता अंसयितारौ अंसयितारः अंसयितासि अंसयितास्थः अंसयितास्थ अंसयितास्मि अंसयितास्वः अंसयितास्मः। आत्मनेपदपक्षे अंसयिता अंसयितारौ अंसयितारः अंसयितासे अंसयितासाथे अंसयिताद्वे अंसयिताहे अंसयितास्वहे अंसयितास्महे। लृटि परस्मैपदपक्षे अंसयिष्यति अंसयिष्यतः अंसयिष्यन्ति अंसयिष्यसि अंसयिष्यथः अंसयिष्यथा अंसयिष्यामि अंसयिष्यावः अंसयिष्यामः। आत्मनेपदपक्षे अंसयिष्यते अंसयिष्येते अंसयिष्यन्ते अंसयिष्यसे अंसयिष्येथे अंसयिष्यद्वे अंसयिष्ये अंसयिष्यावहे अंसयिष्यामहे। ततः लोटि परस्मैपदपक्षे अंसयतु अंसयतात् अंसयताम् अंसयन्तु अंसय अंसयतात् अंसयतम् अंसयत अंसयानि अंसयाव अंसयाम। आत्मनेपदपक्षे अंसयताम् अंसयेताम् अंसयन्ताम् अंसयस्व अंसयेथाम् अंसयध्वम् अंसयै अंसयावहै अंसयामहै। ततः लङि परस्मैपदपक्षे आंसयत् आंसयताम् आंसयन् आंसयः आंसयतम् आंसयत आंसयम् आंसयाव आंसयाम। आत्मनेपदपक्षे आंसयत आंसयेताम् आंसयन्त आंसयथाः आंसयेथाम् आंसयध्वम् आंसये आंसयावहि आंसयामहि। ततः विधिलिङि परस्मैपदपक्षे अंसयेत् अंसयेताम् अंसयेयुः अंसयेः अंसयेतम् अंसयेत अंसयेयम् अंसयेव अंसयेम। आत्मनेपदपक्षे अंसयेत अंसयेयाताम् अंसयेरन् अंसयेथाः अंसयेयाथाम् अंसयेध्वम् अंसयेय अंसयेवहि अंसयेमहि। ततः आशीलिङि परस्मैपदपक्षे अंस्यात् अंस्यास्ताम् अंस्यासुः अंस्याः अंस्यास्तम् अंस्यास्त अंस्यासम् अंस्यास्व अंस्यास्म। आत्मनेपदपक्षे अंसयीषीष्ट अंसयीषीयास्ताम् अंसयीषीरन् अंसयीषीष्ठाः अंसयीषीयास्थाम् अंसयीषीढ्वम् अंसयीषीय अंसयीषीवहि अंसयीषीमहि। ततः लुङि परस्मैपदपक्षे आंसिसत् आंसिसताम् आंसिसन् आंसिसः आंसिसतम् आंसिसत आंसिसम् आंसिसाव आंसिसाम। आत्मनेपदपक्षे आंसिसत आंसिसेताम् आंसिसन्त आंसिसथाः आंसिसेथाम् आंसिसध्वम् आंसिसे आंसिसावहि आंसिसामहि। ततः लृङि परस्मैपदपक्षे आंसयिष्यत् आंसयिष्यताम् आंसयिष्यन् आंसयिष्यः आंसयिष्यतम् आंसयिष्यत आंसयिष्यम् आंसयिष्याव आंसयिष्याम। आत्मनेपदपक्षे आंसयिष्यत आंसयिष्येताम् आंसयिष्यन्त आंसयिष्यथाः आंसयिष्येथाम् आंसयिष्यध्वम् आंसयिष्ये आंसयिष्यावहि आंसयिष्यामहि। ततः णिजभावपक्षे लटि अंसति अंसतः अंसन्ति अंससि अंसथः अंसथ अंसामि अंसावः अंसामः। लिटि अनेकात्वात् आमन्तात् कृभस्तीनाम् अनुप्रयोगः। तत्र कृञि लिटि अंसाञ्चकार अंसाञ्चक्रतुः अंसाञ्चक्रुः अंसाञ्चकर्थ अंसाञ्चक्रथुः अंसाञ्चक्र अंसाञ्चकार अंसाञ्चकर अंसाञ्चकृव अंसाञ्चकृम। भूलिटि अंसां बभूव अंसां बभूवतुः अंसां बभूवुः अंसां बभूविथ अंसां बभूवथुः अंसां बभूव अंसां बभूव अंसां बभूविव अंसां बभूविम। असिलिटि अंसामास अंसामासतुः अंसामासुः अंसामासिथ अंसामासथुः अंसामास अंसामास अंसामासिव अंसामासिम। लुटि अंसिता अंसितारौ अंसितारः अंसितासि अंसितास्थः अंसितास्थ अंसितास्मि अंसितास्वः अंसितास्मः। लृटि अंसिष्यति अंसिष्यतः अंसिष्यन्ति अंसिष्यसि अंसिष्यथः अंसिष्यथ अंसिष्यामि अंसिष्यावः अंसिष्यामः। लोटि अंसतु अंसतात् अंसताम् अंसन्तु अंस अंसतात् अंसतम् अंसत अंसानि अंसाव अंसाम। लङि आंसत् आंसताम् आंसन् आंसः आंसतम् आंसत आंसम् आंसाव अंसाम। विधिलिङि अंसेत् अंसेताम् अंसेयुः अंसेः अंसेतम् अंसेत अंसेयम् अंसेव अंसेम। आशीलिङि अंस्यात् अंस्यास्ताम् अंस्यासुः अंस्याः अंस्यास्तम् अंस्यास्त अंस्यासम् अंस्यास्व अंस्यास्म। लुङि
आंसीत् आंसिष्टाम् आंसिषुः आंसीः आंसिष्टम् आंसिष्टा आंसिषम् आंसिष्व आंसिष्म लृङि आंसिष्यत् आंसिष्यतम् आंसिष्यत आंसिष्यम् आंसिष्य पुनः वदामि आंसिष्यत् आंसिष्यताम् आंसिष्यन् आंसिष्यः आंसिष्यतम् आंसिष्यत आंसिष्यम् आंसिष्याव आंसिष्याम इति लृङ्लकारे च रूपाणि भवन्ति। अग्रे कथयति तत्र वटविभाजने व्याख्याता किं कथयति वटिलटि इत्येके इति। परन्तु मूले क्व इदम् अयं विचारः वटिलजि इति अस्ति मूले वटिलटि इति तु नास्ति खलु लजि इत्यस्ति वण्ट इति लञ्जयति अतः व्याख्यातुः एव पाठः शुद्धः कर्तव्यः वा इति लजि इति एवं खलु व्याख्याता कथयति ननु कथादौ अनयोः पाठः व्यर्थः कयोः वटि लजि इत्यनयोः वा कथयति इदितोः अनयोः टकारजकारान्तयोः अदन्तत्वस्य अप्रसक्तेः फलाभावाच्च इत्यतः अदन्तेष्विति कथयति अदन्तेषु पाठबलात् अदन्तत्वे वृद्धिरित्यन्ये इति अदन्तेषु पाठबलात् अदन्तत्वे वृद्धिरित्यन्ये नाम व्याख्याता कथयति अदन्तेषु पाठबलात् वण्टलञ्ज इति कदाचित् अदन्तत्वम् अपि अनयोः विज्ञायते अदन्तत्वस्य च फलाभावात् अतो लोपं बाधित्वा अन्योन्यनिति वृद्धौ अर्तिह्रीलिति पुगित्यर्थः फलितमाह वण्टापयति लञ्जापयति। अग्रे कथयति अदन्तेषु अनेव शाकटायनस्तु कथादीनां सर्वेषां पुकमाः ओहो शाकटायनस्तु इति कथयति ऋषिविशेषोऽयं स तु सर्वेषामपि पुकं कथयति तन्मते कथापयति गणापयति इत्यादि भवति इति सः कथयति। अस्तु वयं रूपाणि वदामः तत्र आम् वटविभाजने इत्यस्य अदन्तत्वादेव रूपाणि वदामः। अत्र णिचि अलोपस्य स्थानिवत्वात् उपधः वृद्ध्यभावे वाटी इति धातुः भवति। अस्य लटि परस्मैपदपक्षे क्षन्तव्यः वटि इत्येव धातुः भवति यतो हि उपधः वृद्धिस्तु नास्ति अतः परस्मैपदपक्षे वटयति वटयतः वटयन्ति वटयसि वटयत्थः वटयथ वटयामि वटयावः वटयामः। आत्मनेपदपक्षे वटयते वटयेते वटयन्ते वटयसे वटयेथे वटयध्वे वटये वटयावहे वटयामहे। ततः लिटि परस्मैपदपक्षे वटयाञ्चकार वटयाञ्चक्रतुः वटयाञ्चक्रुः वटयाञ्चकर्थ वटयाञ्चक्रतुः वटयाञ्चक्र वटयाञ्चकार वटयाञ्चकर वटयाञ्चकृव वटयाञ्चकृम। ततः भुविलिटि वटयां बभूव वटयां बभूवतुः वटयां बभूवुः वटयां बभूविध वटयां बभूवथुः वटयां बभूव वटयां बभूव वटयां बभूविव वटयां बभूविम। असिलिटि वटयामास वटयामासतुः वटयामासुः वटयामासिथ वटयामासथुः वटयामास वटयामास वटयामासिव वटयामासिम। आत्मनेपदपक्षे वटयाञ्चक्रे वटयाञ्चक्राते वटयाञ्चक्रिरे वटयाञ्चकृषे वटयाञ्चक्राथे वटयाञ्चकृड्वे वटयाञ्चक्रे वटयाञ्चकृभे वटयाञ्चकृमहे। ततः अग्रे लुटि परस्मैपदपक्षे वटयिता वटयितारौ वटयितारः वटयितासि वटयितास्थः वटयितास्थ वटयितास्मि वटयितास्वः वटयितास्मः। आत्मनेपदपक्षे वटयिता वटयितारौ वटयितारः वटयितासे वटयितासाथे वटयिताद्वे वटयिताहे वटयितास्वहे वटयितास्महे। लृटि परस्मैपदपक्षे वटयिष्यति वटयिष्यतः वटयिष्यन्ति वटयिष्यसि वटयिष्यथः वटयिष्यथ वटयिष्यामि वटयिष्यावः वटयिष्यामः। आत्मनेपदपक्षे
वटयिष्यते वटयिष्येते वटयिष्यन्ते वटयिष्यसे वटयिष्येथे वटयिष्यध्वे वटयिष्ये वटयिष्यावहे वटयिष्यामहे। लोटि परस्मैपदपक्षे वटयतु वटयतात् वटयतां वटयन्तु वटय वटयतात् वटयतं वटयत वटयानि वटयाव वटयाम आत्मनेपदपक्षे वटयतां वटयेतां वटयन्तां वटयस्व वटयेथां वटयध्वं वटयै वटयावहै वटयामहै। लङि परस्मैपदपक्षे अवटयत् अवटयताम् अवटयन् अवटयः अवटयतम् अवटयत अवटयम् अवटयाव अवटयाम आत्मनेपदपक्षे अवटयता अवटयेताम् अवटयन्त अवटयथाः अवटयेथाम् अवटयध्वम् अवटये अवटयावहि अवटयामहि। विधिलिङ्गि परस्मैपदपक्षे वटयेत् वटयेतां वटयेयुः वटयेः वटयेतं वटयेत वटयेयं वटयेव वटयेम आत्मनेपदपक्षे वटयेता वटयेयातां वटयेरन् वटयेथाः वटयेयाथां वटयेध्वं वटयेय वटयेवहि वटयेमहि। आशीलिङ्गि परस्मैपदपक्षे वट्यात् वट्यास्तां वट्यासुः वट्याः वट्यास्तं वट्यास्ता वट्यासं वट्यास्व वट्यास्म आत्मनेपदपक्षे वटयिषीष्ट वटयिषियास्तां वटयिषीरन् वटयिषीष्ठाः वटयिषियास्थां वटयिषीध्वं वटयिषीय वटयिषीवहि वटयिषीमहि। लङि परस्मैपदपक्षे अवटयत् अवटयताम् अवटयन् अवटयः अवटयतम् अवटयत अवटयन् अवटयाव अवटयाम आत्मनेपदपक्षे अववटत अववटेताम् अववटन्त अववटथाः अववटेथाम् अववटध्वम् अववटे अववटावहि अववटामहि। ततः लृङि परस्मैपदपक्षे अवटयिष्यत् अवटयिष्यताम् अवटयिष्यन् अवटयिष्यः अवटयिष्यतम् अवटयिष्यत अवटयिष्यम् अवटयिष्याव अवटयिष्याम आत्मनेपदपक्षे अवटयिष्यत अवटयिष्येताम् अवटयिष्यन्त अवटयिष्यथाः अवटयिष्येथाम् अवटयिष्यध्वम् अवटयिष्ये अवटयिष्यावहि अवटयिष्यामहि इति इमानि रूपाणि भवन्ति। ततः अग्रे लजप्रकाशने अनेवनेवने तत्र सत्यं सत्यं वटविभाजने इत्युक्तं खलु। अग्रे अस्ति लजप्रकाशने लज इति। अत्रापि तथैव इणिचि अल्लोपे च सति अल्लोपस्य स्थानिवद्भावात् उपधा वृद्ध्यभावे लजि इति धातुः भवति। अस्य लटि परस्मैपदपक्षे लजयति लजयतः लजयन्ति लजयसि लजयथः लजयथ लजयामि लजयावः लजयामः। आत्मनेपदपक्षे लजयते लजयेते लजयन्ते लजयसे लजयेथे लजयध्वे लजये लजयावहे लजयामहे। ततः लिटि परस्मैपदपक्षे लजयाञ्चकार लजयाञ्चक्रतुः लजयाञ्चक्रुः लजयाञ्चकर्थ लजयाञ्चक्रतुः लजयाञ्चक्र लजयाञ्चकार लजयाञ्चकर लजयाञ्चक्रुः लजयाञ्चक्रम भुविलिटि लजयां बभूव लजयां बभूवतुः लजयां बभूवुः लजयां बभूविथ लजयां बभूवथुः लजयां बभूव लजयां बभूव लजयां बभूविव लजयां बभूविम। असिलिटि लजयामास लजयामासतुः लजयामासुः लजयामासिथ लजयामासथुः लजयामास लजयामास लजयामासिव लजयामासिम। आत्मनेपदपक्षे लजयाञ्चक्रे लजयाञ्चक्राते लजयाञ्चक्रिरे लजयाञ्चक्रिषे लजयाञ्चक्राथे लजयाञ्चक्रिड्वे लजयाञ्चक्रे लजयाञ्चक्रुवहे लजयाञ्चक्रुमहे। ततः लुटि परस्मैपदपक्षे लजयिता लजयितारौ लजयितारः लजयितासि लजयितास्थः लजयितास्थः लजयितास्मि लजयितास्वः लजयितास्मः। आत्मनेपदपक्षे लजयिता लजयितारौ लजयितारः लजयितासे लजयिता लजयितारौ लजयितारः लजयितासे लजयितासाथे लजयिताध्वे लजयिताहे लजयितास्वहे लजयितास्महे। ततः लृटि परस्मैपदपक्षे लजयिष्यति लजयिष्यतः लजयिष्यन्ति लजयिष्यसि लजयिष्यथः लजयिष्यथ लजयिष्यामि लजयिष्यावः लजयिष्यामः। आत्मनेपदपक्षे लजयिष्यते लजयिष्येते लजयिष्यन्ते लजयिष्यसे लजयिष्येथे लजयिष्यध्वे लजयिष्ये लजयिष्यावहे लजयिष्यामहे। लोटि परस्मैपदपक्षे लजयतु लजयतात् लजयतां लजयन्तु लजय लजयतात् लजयतं लजयत लजयानि लजयाव लजयाम। आत्मनेपदपक्षे लजयतु लजयत लजयतां लजयेतां लजयन्तां लजयस्व लजयेथां लजयध्वं लजयै लजयावहै लजयामहि। ततः लङि परस्मैपदपक्षे अलजयत् अलजयताम् अलजयन् अलजयः अलजयतम् अलजयत अलजयम् अलजयाव अलजयाम। आत्मनेपदपक्षे
अलजयत अलजयेताम् अलजयन्त अलजयथाः अलजयेथाम् अलजयध्वम् अलजये अलजयावहि अलजयामहि विधिलिङ्गे परस्मैपदपक्षे लजयेत् लजयेतां लजयेयुः लजयेः लजयेतं लजयेत लजयेयं लजयेव लजयेम आत्मनेपदपक्षे लजयेत लजयेयातां लजयेरन् लजयेथाः लजयेयाथां लजयेध्वं लजयेय लजयेवहि लजयेमहि ततः आशीलिङ्गे परस्मैपदपक्षे लज्जात् लज्जास्तां लज्जासुः लज्जाः लज्जास्तं लज्जास्त लज्जासं लज्जास्व लज्जास्म आत्मनेपदपक्षे लजयिषीष्ट लजयिषीयास्तां लजयिषीरन् लजयिषीष्ठाः लजयिषीयास्तां लजयिषीढ्वं लजयिषीय लजयिषीवहि लजयिषीमहि ततः लुङि परस्मैपदपक्षे अललजत् अललजत् अललजताम् अललजन् अललजः अललजतम् अललजत अललजम् अललजाव अललजाम आत्मनेपदपक्षे अललजत अललजेताम् अललजन्त अललजथाः अललजेथाम् अललजध्वम् अललजे अललजावहि अललजामहि ततः लृङि परस्मैपदपक्षे अलजयिष्यत् अलजयिष्यताम् अलजयिष्यन् अलजयिष्यः अलजयिष्यतम् अलजयिष्यत अलजयिष्यम् अलजयिष्याव अलजयिष्याम आत्मनेपदपक्षे अलजयिष्यत अलजयिष्येताम् अलजयिष्यन्त अलजयिष्यथाः अलजयिष्येथाम् अलजयिष्यध्वम् अलजयिष्ये अलजयिष्यावहि अलजयिष्यामहि इति आम् केचन तद् मूले उक्तं खलु मतान्तरमुक्तं खलु वटिलजि इत्येके नाम इदित्वेन केचन अत्र पाठं कुर्वन्ति सम्यक् तत्र व्याख्यात्राविवरणमुक्तमेव खलु ननु कथादौ अनयोः पुनः पठन् अस्मि ननु कथादौ अनयोः पाठो व्यर्थः इदितोः अनयोः टकारजकारान्तयोः अदन्तत्वस्य अप्रसक्तेः फलाभावाच्च इत्यतः अदन्तेष्विति नाम अदन्तेषु पाठबलात् अदन्तत्वे वृद्धिः इत्यन्ये अदन्तेषु पाठबलात् अदन्तत्वे वृद्धिः ओहो अदन्तत्वे सति वृद्धिः भवति इति अन्ये केचन कथयन्ति तथा चेत् तथा यदि व्याख्यानं स्यात् तर्हि तु एवं खलु तर्हि तु अदन्तत्वे सति वृद्धिः यदि स्यात् तर्हि तु वाटयति लाजयति इत्यादिकं किमपि स्यात् खलु अस्तु व्याख्यात्र पुनः किमुक्तमग्रे अदन्तेषु पाठबलात् वण्टलञ्ज कदाचित् अदन्तत्वमपि अनयोः विज्ञायते ओहो अयमर्थः वा अस्तु वण्टलञ्ज अदन्तत्वस्य च फलाभावात् अतः लोपं बाधित्वा अचुन्यणिति वृद्धौ अर्तिह्रीति पुगित्यर्थः अस्तु एवमेवं तर्हि वण्टापयति इत्यादीनि रूपाणि भवन्ति अस्तु अस्तु भवतु तर्हि आदौ पुकः चर्चा पश्चात् आदौ इदित्वेन एव अनयोः रूपाणि कथयामः तत्र लटिपरस्मैपदपक्षे वण्टयति वण्टयतः वण्टयन्ति वण्टयसि वण्टयथः वण्टयथ वण्टयामि वण्टयावः वण्टयामः अर्थः स एव कः प्रकाशनार्थः ततः आम् तत्र आत्मनेपदपक्षे वण्टयते वण्टयेते वण्टयन्ते वण्टयसे वण्टयेथे वण्टयध्वे वण्टये वण्टयावहे वण्टयामहे ततः लिटिपरस्मैपदपक्षे वण्टयाञ्चकार वण्टयाञ्चक्रतुः वण्टयाञ्चक्रुः वण्टयाञ्चकर्थ वण्टयाञ्चक्रतुः वण्टयाञ्चक्र वण्टयाञ्चकार वण्टयाञ्चकर वण्टयाञ्चकृव वण्टयाञ्चकृम आत्मनेपदपक्षे वण्टयाञ्चक्रे वण्टयाञ्चक्र नैव भुविलिटि वण्टयाम्बभुव वण्टयाम्बभुवतुः वण्टयाम्बभूवुः वण्टयाम्बभूविथ वण्टयाम्बभूवतुः वण्टयाम्बभुव वण्टयाम्बभूव वण्टयाम्बभूविव वण्टयाम्बभूविम एवं खलु तथा असिलिटि वण्टयामास वण्टयामासतुः वण्टयामासुः वण्टयामासिथ वण्टयामासथुः वण्टयामास वण्टयामास वण्टयामासिव वण्टयामासिम ततः आम् आत्मनेपदपक्षे वण्टयाञ्चक्रे वण्टयाञ्चक्राते वण्टयाञ्चक्रिरे वण्टयाञ्चकृषे वण्टयाञ्चक्राथे वण्टयाञ्चकृड्ढे वण्टयाञ्चक्रे वण्टयाञ्चकृवहे वण्टयाञ्चकृमहे ततः लुटिपरस्मैपदपक्षे वण्टयिता वण्टयितारो वण्टयितारः वण्टयितासि वण्टयितास्थः वण्टयितास्थ वण्टयितास्मि वण्टयितास्वः वण्टयितास्मः आत्मनेपदपक्षे
वंटयिता वंटयितारौ वंटयितारः वंटयितासे वंटयितासाथे वंटयिताद्भे वंटयिताहे वंटयितास्वहे वंटयितास्महे। ततः लृटिपरस्मैपदपक्षे वंटयिष्यति वंटयिष्यतः वंटयिष्यन्ति वंटयिष्यसि वंटयिष्यथः वंटयिष्यथः वंटयिष्यामि वंटयिष्यावः वंटयिष्यामः। आत्मनेपदपक्षे वंटयिष्यते वंटयिष्येते वंटयिष्यन्ते वंटयिष्यसे वंटयिष्येथे वंटयिष्यद्भे वंटयिष्ये वंटयिष्यावहे वंटयिष्यामहे। ततः लोटि परस्मैपदपक्षे वंटयतु वंटयतात वंटयतां वंटयन्तु वंटय वंटयतात वंटयतं वंटयत वंटयानि वंटयाव वंटयाम। आत्मनेपदपक्षे वंटयतां वंटयेतां वंटयन्तां वंटयस्व वंटये नैव वंटयतां वंटये वंटयतां वंटयेतां वंटयन्तां वंटयस्व वंटयेथां वंटयध्वं वंटयै वंटयावहै वंटयामहि। लङि परस्मैपदपक्षे अवंटयत् अवंटयताम् अवंटयन् अवंटयः अवंटयतम् अवंटयत अवंटयम् अवंटयाव अवंटयाम। आत्मनेपदपक्षे अवंटयता अवंटयेताम् अवंटयन्त अवंटयथाः अवंटयेथाम् अवंटयध्वम् अवंटये अवंटयावहि अवंटयामहि। ततः विधिलिङि परस्मैपदपक्षे वंटयेत् वंटयेतां वंटयेयुः वंटयेः वंटयेतं वंटयेत वंटयेयं वंटयेव वंटयेम। आत्मनेपदपक्षे वंटयेत वंटयेयातां वंटयेरन् वंटयेथाः वंटयेयाथां वंटयेध्वं वंटयेय वंटयेवहि वंटयेमहि। ततः आशीलिङि परस्मैपदपक्षे वंट्यात् वंट्यास्तां वंट्यासुः वंट्याः वंट्यास्तं वंट्यास्ता वंट्यासं वंट्यास्व वंट्यास्म। आत्मनेपदपक्षे वंटयिषीष्ट वंटयिषीयास्तां वंटयिषीरन् वंटयिषीष्ठाः वंटयिषीयास्थां वंटयिषीढ्वं वंटयिषीय वंटयिषीवहि वंटयिषीमहि। लुङि परस्मैपदपक्षे अववंटत् अववंटताम् अववंटन् अववंटः अववंटतम् अववंटत अववंटम् अववंटाव अववंटाम। आत्मनेपदपक्षे अववंटत अववंटेताम् अववंटन्त अववंटथाः अववंटेथाम् अववंटध्वम् अववंटे अववंटावहि अववंटामहि। ततः लृङि परस्मैपदपक्षे अवंटयिष्यत् अवंटयिष्यताम् अवंटयिष्यन् अवंटयिष्यः अवंटयिष्यतम् अवंटयिष्यत अवंटयिष्यम् अवंटयिष्याव अवंटयिष्याम। आत्मनेपदपक्षे अवंटयिष्यत अवंटयिष्येताम् अवंटयिष्यन्त अवंटयिष्यथाः अवंटयिष्येथाम् अवंटयिष्यध्वम् अवंटयिष्ये अवंटयिष्यावहि अवंटयिष्यामहि। ततः अग्रे लजि इत्येके अतः इदित्वान्नं भविष्यति लञ्जि इति धातुः। अतः तस्य लटि परस्मैपदपक्षे लञ्जयति लञ्जयतः लञ्जयन्ति लञ्जयसि लञ्जयथः लञ्जयथ लञ्जयामि लञ्जयावः लञ्जयामः। आत्मनेपदपक्षे लञ्जयते लञ्जयेते लञ्जयन्ते लञ्जयसे लञ्जयेथे लञ्जयध्वे लञ्जये लञ्जयावहे लञ्जयामहे। ततः लिटि परस्मैपदपक्षे लञ्जयाञ्चकार लञ्जयाञ्चक्रतुः लञ्जयाञ्चक्रुः लञ्जयाञ्चकर्थ लञ्जयाञ्चक्रतुः लञ्जयाञ्चक्र लञ्जयाञ्चकार लञ्जयाञ्चक्र लञ्जयाञ्चक्रुव लञ्जयाञ्चकृम। ततः भुविलिटि लञ्जयां बभूव लञ्जयां बभूवतुः लञ्जयां बभूवुः लञ्जयां बभूविथ लञ्जयां बभूवथुः लञ्जयां बभूव लञ्जयां बभूव लञ्जयां बभूविव लञ्जयां बभूविम। असिलिटि लञ्जयामास लञ्जयामासतुः लञ्जयामासुः लञ्जयामासिथ लञ्जयामासथुः लञ्जयामास लञ्जयामास लञ्जयामासिव लञ्जयामासिम। ततः आत्मनेपदे लिटि लञ्जयाञ्चक्रे लञ्जयाञ्चक्राते लञ्जयाञ्चक्रिरे लञ्जयाञ्चकृषे लञ्जयाञ्चक्राथे लञ्जयाञ्चकृढ्वे लञ्जयाञ्चक्रे लञ्जयाञ्चक्रुवहे लञ्जयाञ्चकृमहे। ततः लुटि परस्मैपदपक्षे लञ्जयिता लञ्जयितारौ लञ्जयितारः लञ्जयितासि लञ्जयितास्थः लञ्जयितास्थ लञ्जयितास्मि लञ्जयितास्वः लञ्जयितास्मः। आत्मनेपदपक्षे लञ्जयिता लञ्जयितारौ लञ्जयितारः लञ्जयितासे लञ्जयितासाथे लञ्जयिताद्भे लञ्जयिताहे लञ्जयितास्वहे लञ्जयितास्महे। ततः लृटि परस्मैपदपक्षे लञ्जयिष्यति लञ्जयिष्यतः लञ्जयिष्यन्ति लञ्जयिष्यसि लञ्जयिष्यत्थः लञ्जयिष्यथ लञ्जयिष्यामि लञ्जयिष्यावः लञ्जयिष्यामः। आत्मनेपदपक्षे लञ्जयिष्यते लञ्जयिष्येते लञ्जयिष्यन्ते लञ्जयिष्यसे लञ्जयिष्येथे लञ्जयिष्यध्वे लञ्जयिष्ये लञ्जयिष्यावहे लञ्जयिष्यामहे। लोटि परस्मैपदपक्षे लञ्जयतु लञ्जयतात् लञ्जयतां लञ्जयन्तु लञ्जय लञ्जयतात् लञ्जयतं लञ्जयत लञ्जयानि लञ्जयाव लञ्जयाम। आत्मनेपदपक्षे लञ्जयतां लञ्जयेतां लञ्जयन्तां लञ्जयस्व लञ्जयेथां लञ्जयध्वं लञ्जयै लञ्जयावहै लञ्जयामहि। ततः लङि परस्मैपदपक्षे
अलञ्जयत् अलञ्जयताम् अलञ्जयन् अलञ्जयः अलञ्जयतम् अलञ्जयत अलञ्जयम् अलञ्जयाव अलञ्जयाम आत्मनेपदपक्षे अलञ्जयत अलञ्जयेताम् अलञ्जयन्त अलञ्जयथाः अलञ्जयेथाम् अलञ्जयध्वम् अलञ्जये अलञ्जयावहि अलञ्जयामहि इति इमानि रूपाणि अत्र लङ्लकारे भवन्ति। विधिना आरभ्य रूपाणि वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। श्रौत्रार्हन्ति चणैर्पुण्यैर्महर्षिभिरहरदिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम् पूर्वार्धे कथितास्तुर्यपञ्चम अध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च चुरादिप्रकरणस्यास्य अस्माकं क्रमे एषः 52 पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।